अस्तु मन्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्नासुव यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सर्षिये चामृताय च। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्य 17 पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः। तत्र एकः दोषः मार्जयितुम् इष्यते। मया गतपाठे 29 इति उक्तम्। अत्र प्रायः 39 39 सन्ति। 29 न 39 विष्णुनामानि सन्ति। तानि नामानि पठ्यमानानि सन्ति। तेषु नामसु इमानि कानिचन नामानि अस्माभिः पठितानि। विष्णुर्नारायणः कृष्णो वैकुण्ठो विष्टरश्रवाः दामोदरो हृषीकेशः केशवो माधवस्वभूः इति। एषः 17 पाठः आसीत्। अधुना अस्माकं क्रमे अस्याः कक्षायाः अस्य स्वर्गवर्गस्य 18 पाठः आरब्धः भवति। तत्र अग्रिमे श्लोके यानि विष्णोः नामान्युक्तानि तानि एकवारं पश्यामः। दैत्यारिः पुण्डरीकाक्षो गोविन्दो गरुडध्वजः पीताम्बरोच्युतः शार्ङ्गी विश्वक्सेनो जनार्दनः इति। एतेषाम् अस्मिन् श्लोके ये शब्दाः आगताः तेषां क्रमशः व्युत्पत्तिचिन्तनम् अधुना वयं करिष्यामः। तत्र दैत्यारिः अस्य शब्दस्य वयं निर्वचनं पश्यामः। तत्र पश्यन्तु। अत्र दैत्यानाम् अरिः। दैत्यशब्दः दानवार्थे अथवा राक्षसार्थे प्रसिद्धः अस्माभिः ज्ञायते एव। किञ्च दैत्याः दितेः पुत्राः भवन्ति इति कारणतः दिति शब्दात् दित्यदित्या प्रत्युत्तरपदान्यः इति उक्तं खलु। अतः दिति शब्दात् ण्यप्रत्ययः भवति अपत्यार्थकः। दितेः अपत्यानि दैत्याः। दिति ण्य दिति य तद्धितेषु चामादेः इत्यनेन आदिवृद्धि दि स्थाने ऐ भवति। दि एतस्य इकारस्य ऐ इति भवति। दैति य यस्येति चैत्यनेन इकारलोपः। दैत् य मेलनेन दैत्याः इति रूपं सिद्धं भवति। बहुवचने दैत्याः, षष्ठी बहुवचने दैत्यानाम्। अरिः ऋगतौ इति धातोः अण्णादिके इन् इति प्रत्यये कृते अरिः इति रूपं सिद्धं भवति। सर्वधातुभ्यः इन् इति अथवा बाहुलुकात् इन् प्रत्ययः अत्र वक्तुं शक्यते। यद्यपि अग्रे आगमिष्यति अरिशब्दः, तत्र अस्य निर्वचनम् इतोपि करिष्यते। नाम शत्रुः धातोः गुणः भवति। इन् एतस्य इ अवशिष्यते। ऋ इन् ऋ इ सार्वधातुकार्धधातुकयोः इत्यनेन धातोः अर् इति गुणः। अर् इ अरि विभक्तिकार्यं कुर्मश्चेत् अरिः इति रूपं सिद्धं भवति।
तर्हि सः विष्णुः दैत्यानाम् अरिः अस्ति भवति इति तु विषयः प्रसिद्धः अस्ति एव। यतोहि अ, सः दैत्यानां नाशं करोति, अतः तेषां शत्रुः। यद्यपि विष्णोः शत्रवः न सन्ति केऽपि, परन्तु ते दैत्याः विष्णुम् आत्मानं शत्रुं मन्यन्ते, अथवा आत्मनः शत्रून् मन्यन्ते। अतः लोके एषः व्यवहारः दैत्याः विष्णोः शत्रवः इति। दैत्यारिः पुंसि सामान्या देवे च गरुडध्वजे इति कुत्र कुत्र किम् उदाहरणं दत्तं वर्तते। अग्रिमः शब्दः पुण्डरीकः, न पुण्डरीकाक्षः इति अस्ति। तर्हि तद्विषये किं कथयति? पुण्डरीकम् इव अक्षिणीयस्य इति अस्ति। पुण्डरीकं किं भवति? पुण्डरीकं भवति कमलम्। अतः तद्वत् यस्य नेत्रे स्तः अक्षिणी, अक्षि अक्षिणी अक्षि अक्षिणी अक्षीणि एवं रूपाणि भवन्ति खलु। अतः प्रथमविभक्तेः द्विवचने अक्षिणी इति भवति। सम्यक् बहुव्रीहि समासः भवति। नाम यस्य नेत्रे कमलवत् स्तः इति। तर्हि पुण्डरीक अक्षि सवर्णदीर्घः भवति, पुण्डरीकाक्षि इति जायते। ततः अत्र समासान्तप्रत्ययः भवति। सूत्रं पठति पश्यन्तु। बहुव्रीहौ सक्थ्यक्षणोः स्वाङ्गात् शच। नाम बहुव्रीहि समासे एतादृशः शब्दः यस्य अन्ते सक्थि शब्दः अथवा अक्षि शब्दः भवति, स्वाङ्गवाचकः च सः शब्दः यदि भवति, तर्हि तस्मात् शच इति प्रत्ययः समासान्तो भवति इति। शच इत्यस्य चकारस्य इतसंज्ञा भवति हलन्त्यम् इत्यनेन, षकारस्यापि इतसंज्ञा भवति शः प्रत्ययस्य इति सूत्रेण। तस्य लोपः इत्यनेन लोपः भवति अ इति अवशिष्यते। अतः पुण्डरीकाक्षि अ अस्याम् अवस्थायां यस्येति च इत्यनेन पुण्डरीकाक्षि इत्यत्र यः अन्तिमः इकारः तस्य लोपः भवति। पुण्डरीकाक्ष पुण्डरीकाक्ष। ततः विभक्तिकार्यं कुर्मः, सुप्रत्ययः आयाति, तस्य रुत्वविसर्गादिकं कृत्वा पुण्डरीकाक्षः इति रूपं सिद्धं भवति। समीचीनम्। अग्रे किञ्चित् अनुसन्धानपरतः विषयः अस्ति। एतावती व्युत्पत्तिः आलोचिता चेदपि चरति। किं कथयति? पुण्डरीकेषु अक्षीयस्य वा इत्यपि विग्रहेण सम्भवति। एतच्च हरिस्ते साहस्रं कमलबलिमादाय इत्यत्र व्यक्तं। यद्वा पुण्डरीकं लोकात्मकम् अक्षति, अक्षो व्याप्तौ, नाम लोकार्थे पुण्डरीकशब्दः स्वीकृतः वर्तते, तत्र सर्वत्र व्याप्तः अस्ति यः। एतादृशव्युत्पत्तौ कर्मण्यनित्यनेन अणप्रत्ययं कृत्वा अपि पुण्डरीकाक्षशब्दः साधितः वर्तते। पुण्डरीकं क्षायति एवं विग्रहे अपि क्षयि धातोः आतो नुपसर्गे कः इति सूत्रेण कप्रत्ययं कृत्वा अन्येषामपि दृश्यते दीर्घं कृत्वा पुण्डरीकाक्ष इत्यादिकं कृत्वा एतादृशं बहुविधः व्युत्पत्तयः अत्र चर्चिताः वर्तन्ते, सर्वाः नापेक्षिताः। एषा प्रसिद्धा व्युत्पत्तिः अतः प्रथमतया उक्ता का? पुण्डरीकमिव अक्षिणी यस्य, तावदेव शच प्रत्ययन्तम् एतावत्पर्यन्तमपि अत्र भवन्तः स्वीकुर्वन्ति पर्याप्तं भवति। समीचीनम्। अस्तु, इदानीं तत्र कः अग्रिमः शब्दः? गोविन्दः इति अस्ति। अत्र विशिष्टार्थः अस्ति, तत् पश्यामः। पश्यन्तु।
अत्र आयान्तु। गोविन्द गां भुवं भूः का भवति पृथिवी भूः भुवौ भुवः द्वितीया विभक्तेः एकवचने भुवम् इति भवति। अतः पश्यन्तु अत्र गाम् अर्थात् भुवम् अर्थात् धेनुं गो शब्दस्य कति अर्थाः सन्ति पश्यन्तु। भूः अर्थात् पृथिव्यर्थः अस्ति। धेनु अर्थात् गौः इति वदामः खलु दूध देने वाली गाय सः अर्थः अपि अस्ति। स्वर्गः इत्यपि अर्थः अस्ति। वेदः इत्यपि अर्थः अस्ति। तर्हि पश्यन्तु गोशब्दस्य कति अर्थाः सन्ति। हम्म? सर्वेपि अर्थाः अत्र स्वीकर्तुं शक्यन्ते। हम्म? अ, अविदत् नाम ज्ञातवान् अथवा विन्दति अथवा जानाति नाम गां जानाति अथवा भुवं विन्दति अथवा धेनुं विन्दति अथवा स्वर्गं विन्दति अथवा वेदं विन्दति यः सः गोविन्दः भवति। सम्यक्। अतः गो इति उपपदे द्वितीयान्ते गो इति उपपदे विदुल्लाभे ओ लाभार्थकः धातुः स्वीकृतः अस्ति वा सम्यक् अस्तु। नाम प्राप्नोति भुवं प्राप्नोति धेनुं प्राप्नोति स्वर्गं प्राप्नोति वेदं इत्यपि अर्थः। विद् धातुः अपि बहु बफर्थकः अस्ति ज्ञानार्थकः अस्ति लाभार्थकः अस्ति। एतेन लाभार्थकः स्वीकृतः अस्ति। लाभः नाम प्राप्तिः। प्रॉफिट इति अर्थः न प्राप्तिः कस्यापि प्राप्तिः कथञ्चिदपि। हाँ तर्हि किं जातं गो इति उपपदे विद् धातोः पश्यन्तु अत्र एकं वार्तिकम् अत्र भवति कृतप्रकरणे येषां पाठः चलति ते जानन्ति ते तद् वार्तिकं पठितवन्तः सन्ति। गवादिषु विन्देः संज्ञायाम् इति अस्ति। कोऽर्थः नाम गो इत्यादिषु उपपदेषु विद् धातोः संज्ञायां गम्यमानायां शप् प्रत्ययः भवति। एवं खलु का स्थितिः जाता गो विद् श ततः श एतस्य यः शकारः अस्ति खलु तस्य लषक्व तद्धिते इत्यनेन इतसंज्ञा भवति। किम् अवशिष्यते अ अवशिष्यते। का स्थितिः जायते गो विद् अ समीचीनं। ततः एकं सूत्रमस्ति अष्टाध्याय्यं शे मुचादीनां शे परतः मुचादीनां धातूनां नुम् आगमः भवति इति तस्य अर्थः। मुचादिषु विदधातुरपि पठितः अतः तत्र गो विद् अ इत्यवस्थायां विद् इत्यत्र विद् इति धातोः नुमागमः भवति। नुम्मित् तस्य न अवशिष्यते। अतः मिदचोन्त्यात् परः इति परिभाषया विद् इत्यत्र यः अस्ति इकारः वकारात् परतः विद्यमानः तस्य नुमागमः भवति। अतः गो विन् द नकारस्य नष्टावदान्तस्य जरित्यनेन अनुस्वारः भवति गो विन् द पुनः अनुस्वारस्य परसवर्णः इत्यनेन परसवर्णरूपेण नकारः एव लभ्यते। एवं खलु गो विन् द गो गो विन् द आ गोविन्द। तर्हि पश्यन्तु कति अर्थाः सम्भवन्ति यदा गो शब्दस्य नानार्थकत्वात् कति अर्थाः तत्र सम्भवन्ति गोविन्दशब्दस्य ते सर्वेपि अर्थाः विष्णौ सङ्गच्छन्ते इति कारणतः सर्वविधापि अत्र प्रदर्शिता व्युत्पत्तिः अस्माभिः गृहीतुं शक्या। तत् पौराणिकप्रसङ्गः अपि अस्ति वराहरूपेण उद्धरणात् नाम भुवं प्राप्तवान् नाम भुवः प्राप्तिं कृत्वा पुनः जलात् उपरि उद्धृत्य स्थापितवान् पृथ्वीं। एवं रीत्या तत्र उच्यते। हाँ कामधेनोर् ऐश्वर्यप्राप्तेः यत्र धेनु शब्दः धेन्वर्थे गोशब्दः प्रयुक्तः तत्र कामधेनुः या अस्ति सा ऐश्वर्यस्य
दानं करोति। यत्र कामधेनुः भवति तत्र ऐश्वर्यं विलसति। समीचीनम्। अतः एवम् अस्ति न, तादृशम् ऐश्वर्यं प्राप्नोति यः सः गोविन्दः। इन्द्रेण स्वर्गस्य निवेदनात्, गोशब्दस्य इन्द्रशब्द इन्द्रार्थोऽपि प्रयुक्तः खलु। अतः इन्द्रं नाम स्वर्गं, अतः स्वर्गस्य निवेदनात् नाम स्वर्गः, स्वर्गार्थे प्रयुक्तः गोशब्दः, अतः तादृशस्वर्गस्य प्राप्तिः भवति यस्य, सोऽपि गोविन्दः भवति। मत्स्यादिरूपेण वेदाहरणाद्वा, हा? अतः गोशब्दस्य वेदार्थे अपि अस्ति। एतत् सर्वं पुराणप्रसङ्गपरतया उच्यमानं वर्तते। अतः पुराणकथाः येषां स्पष्टाः वर्तन्ते, ये पुराणकथाः सम्यक् जानन्ति, तेषां दृष्टौ तु एतत् सर्वम् नाम इमाः व्युत्पत्तयः इतोपि स्पष्टाः भवितुम् अर्हन्ति। अन्यथा तदेव गाम् अर्थात् धेनुं विन्दति यः सः गोविन्दः इति तु अस्ति एव, तथा तु कर्तुं शक्नुमः। आम्, तदनन्तरम् अग्रिमं नाम भवति गरुडध्वजः। अस्ति खलु, पश्यन्तु अत्र, अत्र अस्ति गरुडध्वजः। अत्र बहुव्रीहिसमासपरतया अस्ति दर्शितं। गरुडः ध्वजः चिह्नम् अस्य। ध्वजशब्दः तत्र चिह्नार्थे अपि प्रयुज्यते। तर्हि बहुव्रीहिः अस्ति, क्लेशः नास्ति। तत्र गरुडशब्दः वृषोदरादिगणे निपात्यते। तथापि एकवारं किञ्चित् सामान्यव्युत्पत्तिं पश्यामः गरुडशब्दस्य कथं कथयति कल्पद्रुमकारः। यद्यपि अमरकोशेऽपि आगच्छेदेव, तथापि एकवारं पश्यन्नस्मि कोशे। हा, गरुद्भ्यां पक्षाभ्यां डयते उड्डयते। ओह, तथा वा। अस्तु अस्तु। गरुत् किं भवति? गरुत् भवति पक्षः। किं वदन्ति आङ्ग्लभाषायां? विंग, एवं खलु। पंख जिसे कहते हैं हिंदी में। तो ऐसे दोनों गरुतों से, अर्थात गरुद्भ्याम अर्थात पक्षाभ्याम डयते उड्डयनं करोति यः, सः भवति गरुडः। सम्यक्। तर्हि गरुत् शब्दः भवति तत्र मूलतः। गरुत् अपि च उणादिसूत्रमपि अस्ति एकं, गिर उडच्, उडच् प्रत्ययः भवति, तस्य उड इति अवशिष्यते। गृ धातोः उड् प्रत्ययं कृत्वापि सिद्ध्यति गरुडशब्दः। प्रकारद्वयेन अस्ति व्युत्पत्तिः, अग्रे आगमिष्यति, तथापि सामान्यतया वदामि। हा, पुनः आरम्भं करोमि। एकः प्रथमः प्रकारः आरब्धः खलु, कः? गरुद्भ्यां पक्षाभ्यां डीयते। तत्र तु गरुड शब्दः अस्ति, गरुत् शब्दः अस्ति, गरुत् डी धातुः। तर्हि तत्र किं क्रियते? वृषोदरा यथोपदिष्टं, क्षन्तव्य, वृषोदरादीनि यथोपदिष्टम् इति सूत्रमस्ति खलु। तत्र वृषोदरादिगणे गरुडशब्दः अन्तर्भाव्यते। ततः गरुद् डी, अस्याम् अवस्थायां गरु डी डी धातुः अस्ति, डयते इति इत्यत्र यः धातुः अस्ति खलु, डीङ् विहाय सा गतौ, सः धातुः अस्ति। अतः गरुत् डी, तथा डप् प्रत्ययः अत्र क्रियते। डप् प्रत्ययस्य अ अवशिष्यते। गरुत् डी अ, ततः किं भवति? टेः इत्यनेन सूत्रेण डी इति धातोः ईकारस्य लोपः भवति। गरुत् ड अ, पुनः पृषोदरादिगणे पाठसामर्थ्यादेव तकारस्यापि लोपः भवति। नाम गरुत् इत्यत्र यः तकारः खलु, तस्य लोपः भवति। अतः गरु ड, गरु ड अ गरुड, बस विभक्तिकार्ये कृते गरुडः इति रूपं सिद्धं भवति। अपरः प्रकारः अपि अस्ति, गिर उडच्, घृ निगरणे इति धातोः उडच् प्रत्ययः क्रियते, तस्य उड अवशिष्यते। घृ उड धातोः गुणः रपरसन् भवति, गर उड गरुड, एवं रीत्या अपि सः शब्दः सिद्धः भवति। एवमेव अत्र ध्वजशब्दोऽपि अस्ति खलु। अतः ध्वज इति धातुरेव न, ध्वजशब्दः, ध्वजः अस्य अस्ति इति ध्वजः, ध्वजः नैव, प्रकारान्तरेण व्युत्पत्तिः द्रष्टव्या।
ध्वज ध्वज धातुरपि अस्ति खलु। गत्यर्थकः ध्वज धातुः अस्ति। ध्वजति इति ध्वजः। एवं विग्रहे ध्वजशब्दात् नन्दिगृहे पदादिभिर्नुनिन चैतन्येन च प्रत्ययं कृत्वापि ध्वजशब्दः साधयितुं शक्यते। हा अस्तु तर्हि गरुडः ध्वजः। ध्वजशब्दः अत्र वस्तुतः चिह्नार्थे प्रयुक्तः दृश्यते। व्याख्यात्रा पश्यन्तु गरुडः ध्वजः अर्थात् चिह्नम् अस्य गरुडध्वजः इति। हम्म, हम्म। सः कः? विष्णुः। विष्णुः गरुडवाहनः अपि उच्यते खलु। तस्य वाहनं गरुडः भवति इति। अस्तु वाहनमेव चिह्नत्वेन विवक्षितं स्याद्वा इति भाति। अस्तु इदानीम् अग्रे महोदय ध्वज इति फ्लैग इति नास्ति वा? सत्यं सत्यं। तर्हि विष्णोः फ्लैग् मध्ये गरुडचिह्नं भवति वा इत्यपि द्रष्टव्यम्। विष्णोः ध्वजे रथस्य ध्वजः यतः केषाञ्चन ध्वजे हनुमान् भवति हम्म। एवं खलु। तर्हि विष्णोः ध्वजे गरुडः भवति वा इति द्रष्टव्यम्। गरुडः चिह्नार्थेपि प्रयुक्तः। तर्हि तस्य चिह्नं नाम क्वचित् अङ्कितम् अस्ति इति न, परन्तु गरुडः यत्र अस्ति तत्र आम् ओह् एषः विष्णोः वाहनम्। गरुडध्वजः गरुडध्वजः इति कृष्णः नाम एव। आमाम्। अतः नाम गरुडः तस्य ध्वजः वर्तते नाम चिह्नम् अस्ति इति वक्तुं शक्यते। नाम चिह्नं नाम तस्य एकं सिम्बल् अस्ति। कस्य? विष्णोः। एवं खलु। यदा इण्डिया मैप् दृष्ट्वा अवगच्छामः भारतं गरुडं दृष्ट्वा एव ओह् तत्र विष्णोः प्रसङ्गः अथवा विष्णोः स्मरणम् अथवा विष्णोः सम्बन्धः ज्ञापितः भवति। तादृशः सः विष्णुः गरुडध्वजः अस्ति। इति अस्तु। एभिः प्रकारैः अत्र समन्वयनं करणीयमिति भावयामि। सम्यक्। इदानीम् अत्र एतत्तु प्रसिद्धं नाम अस्ति बहुद्भिः श्रुतं स्यादेव। पीताम्बरः। पीतम् अम्बरं यस्य सः पीताम्बरः इत्यस्ति। पीतं वयं जानीमः वर्णवाचकशब्दः अस्ति। पाधातोः भावे क्तप्रत्यये कृत्वा एषः शब्दः साध्यते। पुनः धातोः ईत्वं भवति। पीतशब्दः पीतः तत्र एवं पीतम् एतस्य वस्तुतः पानम् इत्यपि अर्थः भवति, परन्तु वर्णवाचकः यः पीतशब्दः अस्ति खलु पिबति वर्णान्तरम् इति पाकर्तरि औणादिक्तप्रत्ययः भवति अत्र वर्णविशेषः। तर्हि अत्र ईत्वं भवति। ईत्वं केन स्यात्? पाधातोः ईकारः केन स्यात्? पाघ्राघ्नास्थान् न व्यतिष्यति मास्थामित्तिकिति तत् किं ईद्यति इत्यन ल्यपि च न तदपि न। सूत्रं विस्मरन् अस्मि पश्यामः किमस्ति। पाघ्रामस्थामात् नैव किति किति अस्ति तस्य सूत्रस्य अन्ते। द्यतिष्यति मास्थामिति न न एतेन इत्थं भवति खलु ईत्वं न भवति खलु। पश्यामः। हा हा ईत्वत् भावेन येषाम् इकारान्तादेशः स्यात् तादौ इति। हा हा तर्हि अत्रैव ईत्वमपि अस्ति प्रायः। पश्यामः अत्र कथयति खलु ईत्वत् ईत्वद्दद्भावयोरपवादः। तर्हि तद् ईत्वं केन भवति? ईघ्राद् अस्य चोक्यचि च ईघ्रादम् इत्यत्र ईकारः अनुवर्तेत, परन्तु तत्र पाधातुः न न प्रसिद्धमस्ति खलु पीतं मया पीतं।
इति प्रयोगः प्रसिद्धः परन्तु महोदय एकं सूत्रमस्ति ईद्यति। तत्तु यति परतः करोति खलु। आम् आम् आम्। अत्र तु यत् नास्ति एकक्षणं हा तत्रैव कदाचित् अनुवृत्तौ लभ्येत एकक्षणम् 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 यति ईद्यति हम्म, हम्म, किं खलु? हा एतदस्ति घुमास्थागापजः इति सम्भलि यस् तत्र तत्र ईद्यति इत्यतः एव ईतायाति पश्यन्तु घुमास्थागा अत्र पा अस्ति पश्यतु पा अस्तु सम्यक् धन्यवादाः। हा तर्हि वर्णविशेषः अम्बरशब्दः अस्ति खलु। अम्बरं तु वस्त्रम् इति भवति खलु। अभिशब्दे भावे घञ् अम्बशब्दः साध्यते। अम्बः शब्दः तं राति अम्बशब्दः शब्दार्थे अस्ति। भवन्तः कल्पद्रुमं पश्यन्ति चेत् अम्बशब्दः शब्दार्थे अस्ति। तर्हि अम्बं राति अर्थात् आदत्ते ददाति। अस्तु आकाशम् अस्ति तदा एव खलु शब्दः सम्भवति। शब्दगुणकम् आकाशम् अतएव वदन्ति खलु तार्किकाः। अतः तादृशम् अम्बं राति इति तद् अम्बरं किं वस्त्रं वस्त्रेण सह आकाशस्य सम्बन्धः कदाचित् नापि स्यात्। कदाचित् प्रकृतिप्रत्यययोः अर्थं संज्ञाम् अनुधावेत् इति आवश्यकं न भवति। तथापि एकवारम् अम्बशब्दस्य अन्येपि अर्थाः द्रष्टव्याः के भवन्ति। अम्ब अम्ब ओ अम्ब तु धातुरेव अस्ति अम्ब तर्हि अम्बरम् इति तु साध्यते खलु। वस्त्र नाम यदि एवं व्युत्पत्तिं स्वीकुर्मः खलु किम् अम्बम् अम्बः अर्थात् शब्दः तं राति अर्थात् आदत्ते आदत्ते अर्थात् नाम ददाति। तर्हि वस्त्रं तथा शब्दं कथं दातुं शक्नोति इति जायते खलु जिज्ञासा। अस्तु एकवारं वाचस्पत्यम् अपि पश्यामः। अम्ब अम्बर अम्ब एकः तु धातुः अस्ति तद्भवतु शब्दार्थकः। अम्बरशब्दः यदि स्वीकरणीयः शब्दकल्पद्रुमे अपि तथैव अस्ति। अम्बः शब्दः तं राति धत्ते शब्दाश्रये आकाशे। अस्तु आकाशार्थे अम्बरशब्दः तु अस्ति एव परन्तु वस्त्रार्थे अपि अस्ति। अतः विष्णोः पौराणिके वाङ्मये यथा स्वरूपं दृश्यते सः पीतवस्त्राणि धृत्वा एव भवति अतः सः पीताम्बरः भवति एवं खलु। अतः आकाशार्थे यदा स्वीकरणीयः तदा तु परम्परया तस्मिन् अर्थे रूढः एव एषः शब्दः स्वीकरणीयः। क्षन्तव्यः वस्त्रार्थे यदा स्वीकरणीयः तदा तु रूढिः एव अत्र स्वीकरणीया। यदि तु तत्र आकाशार्थे स्वीकरणीयः तर्हि तु रूढत्वम् अथवा तदेव प्रकृतिप्रत्ययोः समासे यथा विग्रहः करणीयः क्रियमाणः अस्ति तस्य तु अर्थनिर्वाहः भवितुमर्हति क्लेशः नास्ति। अस्तु अग्रे किमस्ति अच्युतः इति अस्ति खलु। पश्यामः एकवारं मूलपाठम् अच्युतः तदनु शारङ्गी विश्वक्सेनः जनार्दनः झटिति पश्यामः। अस्तु यावन् समयः अस्ति तावत् वा पश्यामः। नास्ति च्युतं च्युतं नाम स्खलनं स्वपदात् यस्य स्खलनं न भवति नाम यः कदापि पतितः न भवति। च्युतः नाम पतितः स्खलितः आचरणे व्यवहारे चरित्रे अथवा कथञ्चिदपि सः अद्वितीयः भवति कदापि न पतति सः अच्युतः भवति। तर्हि नास्ति च्युतं यस्य इति विग्रहे सति तदेव वस्तुतः तदेव किमस्ति वार्तिकं तत् अविद्यमानः पुत्रः अपुत्रः इति रूपं साध्यते खलु। अविद्यमानं च्युतं यस्य सः अच्युतः बहुव्रीहिः अस्ति अत्र कुत्र नास्ति च्युतम् इत्यत्र
नास्ति च्युतम् इति तु विग्रहः अर्थपरतया उच्यते, वस्तुतः अविद्यमानं च्युतम् इति अर्थः तत्र उच्यते। वार्तिकम् अधुना स्मर्यते, नयोस्त्यर्थानां वाच्यो वा चोत्तरपदलोपः, नयोस्त्यर्थानां वाच्यो वा चोत्तरपदलोपः। नाम नयः परतः अस्त्यर्थकाः सन्ति ये शब्दाः उत्तरपदभूताः, तेषां लोपः वक्तव्यः, तच्च बहुव्रीहिसमासः भवति इत्युच्यते। अतः अविद्यमानं च्युतं नाम यस्य स्खलनं नास्ति, यः न कदापि आचरणात् पतति, तर्हि तत् अविद्यमान इति भवति खलु। न विद्यमानः न विद्यमानम् अविद्यमानं, तत्र विद्यमान इति उत्तरपदस्य लोपः भवति तेन वार्तिकेन। अतः अविद्यमान इति रूपं क्षन्तव्यम्, अच्युत इति साक्षात् तथैव यथा अविद्यमानः पुत्रः यस्य सः अपुत्रः तद्वत् अविद्यमानं च्युतं यस्य सः अच्युतः। तर्हि अत्र तथा विग्रहः कथं न कृतः ग्रन्थकारेण इति न शङ्कन्ताम्, अर्थपरतया विग्रहः कृतः अस्ति, नास्ति च्युतम् इति तावत्। अस्तु, ततः अच्युतशब्दः सिद्धः। आम्, शार्ङ्गि इति अस्ति खलु अग्रे, तत्र पश्यन्तु किं कथयति। शृङ्गस्य विकारः शार्ङ्गं, तत् किं, तत् धनुः, एवं खलु। पुरा धनुषः निर्माणं शृङ्गेणापि भवितुमर्हति खलु। नाम यथा बहवः पशवः भवन्ति, तेषां बृहत् बृहत् शृङ्गाणि भवन्ति, तदा नाम शत्रुः हन्तव्यः, क्षन्तव्यः, पशुः हन्तव्यः इति न, पशुः स्वाभाव्येन यदा मरणं प्राप्नोति तदा पशोः विविधैः अङ्गैः बहु किमपि निर्मितं भवति, तस्य मांसेन, शिङ्गैः, खुरादिभिः, अस्थिभिः मानवः बहुविधानि वस्तूनि निर्माय तद् उपयुङ्क्ते। पुरा धनुषः निर्माणं करोति स्म। अतः तादृशं धनु शारङ्गं भवति। अत्र शृङ्गशब्दात् तस्य विकारः अनेन सूत्रेण अणप्रत्ययः भवति। शृङ्ग अण, अणः अवशिष्यते, शृङ्ग अ, तद्धितेषु चामादेः इत्यनेन आदिवृद्धिः भवति, ऋवर्णस्य स्थाने आर् इति भवति। आरङ्ग शारङ्ग, न न न न न, अण न भवति, अनुदात्तादेश्च, अनुदात्तादेश्च अनुदात्तादेश्च एतावदेव अस्ति वा सूत्रमेतत्। अनुदात्तादे ओ रञ् इत्यतः अञ् अनुवर्तते वा, एकवारं पश्यामि। अनुदात्तादेश्च अनुदात्तादे रञ्, सम्यक् अस्तु, अनुदात्तादेरञ्। तर्हि एतेन एवं न सूत्रं लेखनीयं खलु इति भाति मम, अथवा अस्य सविधे एवं पाठः स्यात् वा न ज्ञायते। अयं प्रत्ययः भवति, अण न भवति, अयं भवति। अस्तु, तस्य विकारः इत्यर्थे। ततः परं पश्यन्तु, शारङ्गशब्दः सिद्धः खलु, इतः परं पश्यन्तु, तत् अस्य अस्ति, नाम शारङ्गम् अस्य अस्ति इति अर्थे शारङ्गशब्दात् इनि प्रत्ययः भवति। केन? अत इनि ठनौ, सूत्रमत्र दत्तवान् अस्ति, पश्यन्तु, अत इनि ठनौ, शारङ्ग इनि, इनि एतस्य इन् अवशिष्यते, शारङ्ग इन्, ततः यस्य चैतन्येन अलोपः भवति, शारङ्ग इन्, शारङ्गिन् इति नकारान्तशब्दः सिद्धः भवति। यथा स्वामिन् एतस्य स्वामी, स्वामिनौ, स्वामिनः इति रूपाणि भवन्ति, तद्वत् शारङ्गिन् इत्येतस्य शारङ्गी, शारङ्गिनौ, शारङ्गिनः एवं रूपाणि भवन्ति। तर्हि तादृशं धनुः भवति तस्य सविधे, कस्य सविधे? विष्णोः सविधे, अतः सः शारङ्गी इत्युच्यते, एवं खलु। धनुः च नपुंसकलिङ्गे भवति, धनुः, धनुषि, धनुषि। अग्रे शब्दः अस्ति विश्वक्सेनः, एवं खलु। अत्र पश्यन्तु, अत्र विशेषः द्रष्टव्यः अस्ति, अन्ते परिजनार्दनशब्दमपि पश्यामः। अत्र पश्यन्तु, विषु शब्दः नानार्थः निपातः, नाम क्वचित् निपातः अस्ति, चादिषु वा स्वरादिषु वा निपातसंज्ञा भवति, निपातानाम् अव्ययत्वमपि भवति। कस्मिन् अर्थे? नानार्थे। नाना एकस्य को अर्थः? अनेकः, अथवा अनेकत्वम्, अनेकत्वार्थकः नाना शब्दः भवति इत्यर्थः।
तर्हि विषु अर्थात् नाना अंचति नाम बहुत्र बहुषु स्थलेषु नाना स्थलेषु अथवा नाना प्रकारेण गतिं करोति अंचति अंचु गति अंचु गतिपूजनयोः गत्यर्थकः पूजार्थकः च वर्तते अतः अत्र किं भवति विषु इति उपपदे सति अंच अंचु गति पूजनयोः तस्य अंच इति अवशिष्यते उदित अस्ति सः धातु उकारस्य इति संज्ञा भवति सम्यक् तर्हि विषु इति उपपदे अंच धातोः ऋत्विक दद्रिक स्र दिगुष्णिकं चुजिकृञ्च इति एकं सूत्रमस्ति एतेन सूत्रेण क्विन् प्रत्ययः क्रियते समीचीनं क्वीन क्वीनः सर्वलोपः भवति किमपि न अवशिष्यते नकारस्य फलन्त्यं ककारस्य लशक्व तद्धिते वेरप्रक्तस्य इत्यनेन वकारस्य इकारस्तु उच्चारणार्थम् समीचीनं ततः आम् विश्वञ्च इति आगतं खलु इदानीम् अत्र किञ्चित् प्रक्रियां विलिख्य दर्शयामि अत्र पश्यन्तु विषु विषु अंच क्विन् कृतः अस्ति तस्य सर्वलोपः जातः एवं खलु इदानीम् एकं सूत्रमस्ति अनिदितां हल उपधायाः ङिति वस्तुतः एषः धातु नोपदः भवति अन् क्षन्तव्यम् अन् च एवं भवति वस्तुतः एषः धातु अन् च पश्चात् नकारस्य अनुस्वारः भवति अनुस्वारस्य इपरसवर्णेन पुनः ञकारः लभ्यते वस्तुतः नकारः एव अस्ति अत्र अतः किम् अवशिष्यते अ अवशिष्यते तर्हि का स्थितिः जायते विश् अन् न लोपः जातः विश्व अच् अच् महोदय विश्व क्षन्तव्यं विषु विषु हा हा सम्यक् अनिदितां हलुपुतः इत्यनेन उकारस्य क्षन्तव्यं नकारस्य लोपः जातः धातोः विशिष्टः अच् विषु उपपदं तथैव अस्ति विश्वच् सम्यक् तर्हि अत्र किं भवति स्त्रीत्वविवक्षायां पश्यन्तु किं कथयति एषः उगितश्च इति ङीप् सम्यक् एतेन सूत्रेण स्त्रीत्वविवक्षायां ङीप् प्रत्ययः भवति ङीपः किम् अवशिष्यते इ अवशिष्यते अवगम्यते इदानीं आम् एकं सूत्रमस्ति अचः किं सूत्रमस्ति अचः तेन अचः इत्यनेन सूत्रेण अच् धातोः अकारस्य लोपः भवति सम्यक् का स्थितिः जायते विषु च ई मेलनेन विषु ची इति रूपं सिद्धं भवति स्त्रीलिङ्गे सुप्रत्ययः आगच्छति हल्ङ्याभ्यो दीर्घात् श्रुतिस्तुत्तम हलित्यनेन तस्य लोपः भवति विषूची इति जायते इदानीं पश्यन्तु तर्हि विषूची का भवति विषु अर्थात् नानाप्रकारेण अंचति नाम गतिं करोति या सा का विषूची भवति सम्यक् इदानीम् अत्र आगच्छन्तु विषूची सेना यस्य सः विश्वक्सेनः भवति नाम यस्य सेना नानाप्रकारेण गतिं करोति तादृशः सः विष्णुः विश्वक्सेनः इत्युच्यते कृष्णं विष्णुत्वेन पश्यन्ति यदि कृष्णः एव विष्णुः इति पश्यन्ति तर्हि कृष्णस्य सेना तु बहुविधः आसीत् खलु एवं खलु अर्जुनस्य माध्यमेन बहुविधानां सेनानाम् अक्षौहिणीनाम् आयोजनं कारयित्वा युद्धं कारितवान् न वा बहुविधरीत्या समन्वयनं भवितुमर्हति अस्तु तर्हि अत्र पश्यन्तु अत्र अस्ति विचारः विषूची सेना यस्य सम्यक् इदानीं विषूची सेना यस्य तर्हि तत्र पदद्वयं भवति बहुव्रीहौ विषूची सेना समीचीनं रूपं किं निर्मातव्यमस्ति अस्माभिः विश्वक्सेनः रूपं तु एतदेव निर्मातव्यमस्ति विश्वक्सेनः तर्हि विषूची सेना इति द्वाभ्यां पदाभ्यां
कथं विश्वक्सेनः इति प्रयोगः लभ्यते इति चेत् अत्र पुंवद्भावव्यवस्था भवति। सूत्रमस्ति स्त्रियाः पुंवद्भाषपुंसकादनुं स्त्रियामपूर्णि प्रियादिषु दर्शयामि। अत्र पश्य स्त्रियाः पुंवद्भाषपुंसकादनुं समानाधिकरणे स्त्रियामपूर्णि प्रियादिषु। अनेन किं क्रियते समानाधिकरणे सेना इति शब्दे परे विशूचि इति स्त्रीलिङ्गे विद्यमानस्य शब्दस्य पुंवद्भावः क्रियते। विशूचि इति स्त्रीलिङ्गे अस्माभिः कथं कथं साधितं भवन्तः पश्यन्तः एव सन्ति। विशूचि एतस्य पुल्लिङ्गः भवति विश्वक्। वस्तुतः विश्वच् च इति भवति कुत्वं कृत्वा विश्वक् इति जायते। विशु प्लस् अक् यणसन्धिः भवति विश्वक्। अत्र अत्र अस्यां स्थितौ भवति तत्। अत्र वयं स्त्रीलिङ्गे कानिचन विशिष्टानि कार्याणि कुर्मः। ङीपं कुर्मः। अचः अनेन सूत्रेण स्त्रीलिङ्गविवक्षायामेव अकारस्यापि लोपः भवति। तद् मया सर्वम् उक्तम्। पुंवद्भावं यदा कुर्मः तदा विश्वक् इत्येव अवशिष्यते। तर्हि विश्वक् सेना। पुनः बहुव्रीहौ तदेव किमस्ति तत् गोस्त्रियोरुपसर्जनस्य इत्यनेन सेना इत्यत्र विद्यमानस्य आकारस्य ह्रस्वः भवति विश्वक्सेना। पुनः ऋत्वं विसर्गः विश्वक्सेनः इति रूपं भवति। समीचीनं। तर्हि तादृशः अस्ति अस्माकम् एषः विष्णुः। अन्तिमं नाम अद्यतनपाठे पठामः। महोदय तत्र दीर्घ उकारः कथम् अभवत्? हा सत्यं सः विषयः नोक्तः मया। एकं सूत्रमस्ति चौ दर्शयामि अधुनैव दर्शयामि। सम्यक् प्रश्नः कृतः। एतद् न चौ सूत्रद्वयमस्ति। प्रथमं न एतत् चिन्तयामि अहं। पश्यन्तु लुप्तानकार लुप्ताकारे अंचतौ परे नाम ऐसा धातु अंच जब परे हो जिसके नकार का लोप हो जाता हो। लुप्ताकार नकारे अंचतो। हाँ यस्य अकारस्यापि लुप्तः अकारः यस्य नकारश्च यस्य यस्य अकारस्यापि लोपः जातः भवति नकारस्यापि लोपः जातः भवति। तादृशः अत्र चि शब्देन विवक्ष्यते। अत्र तादृशपरे पूर्वस्य अणः दीर्घः स्यात्। जैसे कि प्राच में प्र के अ को हो गया दीर्घ आ हो गया प्राच। प्रतीचः प्रतीचा तद्वदेव अत्र आगच्छन्तु। अत्र अस्माभिः किं कृतम् अकारस्य लोपः कृतः नकारस्यापि लोपः कृतः। अत्र तादृशः च इति नाम तत्र चौ इत्यत्र चि इत्यनेन तादृशः एव अञ्चधातुः गृह्यते यस्य नकारस्यापि लोपः जातः भवति अकारस्यापि लोपः जातः भवति। ततः पूर्वं यः अण् तस्य दीर्घः भवति केन चौ इत्यनेन सूत्रेण। अतः का स्थितिः जायते विषु च इ मेलनेन विषूचि इति जायते। स्पष्टं महोदय? आम् महोदय धन्यवादः। अग्रे अस्ति जनार्दनः। महोदय क्षम्यतां महोदय अत्र विषु इति यः मूलशब्दः अस्ति अयं शब्दः धातुः अस्ति महोदय अव्ययम् अस्ति? नैव अव्ययम् अस्ति निपातः। अस्तु महोदय। जनार्दनः इति पश्यन्तु। तर्हि तत्र किं कथयति पश्यन्तु। अत्र प्रसिद्धशब्दः अस्ति। आदौ जन इत्यत्र कथं वयम् अनुभवामः जनार्दन इत्यत्र किम् अनुभवामः। जन इति एकः शब्दः श्रूयते अर्दनः इति अपरः शब्दः श्रूयते। अतः जननं जनः भावे घञ् नाम जनी प्रादुर्भावे इति धातोः जनी एतस्य जनी इति ईदित् अस्ति धातु तस्य जन् अवशिष्यते। जन् जन तर्हि अत्र वृद्धिः प्राप्ता भवति। घञ् ङित् अस्ति खलु अतः आतोपधाय इत्यनेन वृद्धिः प्राप्ता भवति जकारोत्तरवर्तिनः अकारस्य। तथा चेत् जानः इति भवेत् परन्तु निषेधः अस्ति वृद्धेः जनीवध्योश्च इति न वृद्धिः नाम वृद्धिः न भवति। अतः जानः इति न भवति जनः इत्येव भवति। जनो जन्म
जनः इत्यस्य को अर्थः जन्म खलु। तम् अर्दयति जनार्दन। सम्यक्। कः धातुः? अर्धहिंसायाम् इत्यस्ति धातुः। अतः तादृशं जनम् अर्दयति नाम जन्मनः अर्दनं नाम हिंसा शब्देन अत्र किं विवक्षितमस्ति? तस्य अपायं करोति। इदानीं भक्तः यदा भक्तिं करोति वा न वा, तर्हि तस्य भक्तेः परमोद्देश्यं किं भवति? पुरुषार्थचतुष्टयमिति वदामः खलु, धर्मार्थकाममोक्षाः इति। मोक्षः नाम किम्? मुच्यते मोक्षणे। मोक्ष अर्थात् छूट जाना, मुक्तैर्भाव्य इति मोक्षः। तर्हि मुक्तिः नाम का? नाम एतत् जननं एतत् जन्म पुनः न भवेत्, एतत् मरणं च पुनः न भवेत्, पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनमिति न भवेत्। अतः तादृशं जन्म अपाकरोति, यदि तं प्रति कोऽपि गच्छति तन्न भवति इत्यर्थः। तर्हि अत्र पश्यन्तु, नन्द्यादित्वात् ल्युः अर्थात् जन इति उपपदे अर्धधातोः निजन्तात् अर्धधातोः जन अर्ध णिच् ल्यु नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः एतेन ल्यु भवति। ल्यु एतस्य यु अवशिष्यते। सम्यक्। जन अर्ध णिच् यु, योरनाकौ यु स्थाने अनादेशः। जन अर्ध णिच् णिचः इ अवशिष्यते। अन णेरणिटित्यनेन णिचः लोपः भवति। जन अर्ध अन जन अर्दन सवर्णदीर्घः। जनार्दन विभक्तिकार्यं कुर्मश्चेत् जनार्दनः इति। एवमेव अन्याः अपि काश्चन विविधाः व्युत्पत्तयः अत्र उक्ताः वर्तन्ते। जनाः समुद्रस्थ दैत्यभेदाः, समुद्र में रहने वाले कुछ एक राक्षस, उन्हें भी जन कहते हैं। तेषाम् अर्दनं करोति यः सः अपि जनार्दनः जनार्दनः भवितुम् अर्हति। अपि च जनैः अर्ध्यते। अर्धधातुः गत्यर्थकोऽपि अस्ति, याचनार्थकोऽपि अस्ति। मतलब कि हम जैसे जनों के द्वारा जिसके पास याचना की जाती है, तादृशः सः जनार्दनः। एवं रीत्या केचन अर्थाः अत्र जनार्दन शब्दस्य उक्ताः सन्ति। ठीक है जी। अस्तु, अहम् इदानीम् अस्य पाठस्य एतेन पाठेन सम्बद्धान् प्रश्नान् अपि स्वीकरिष्यामि, परन्तु ग्रुप् मध्ये रजनीशमहोदयेन प्रश्नाः कृताः आसन्, तान् एकवारं पश्यामि, समाधानं यदि मम स्फुरति तर्हि करोमि, अन्यथा ज्ञात्वा करोमि। एकक्षणं। शङ्कासमाधानम् अत्र अस्ति। किमुक्तं? केशवः इति, केशव मतुबर्थे अत्र प्रशस्ताः इति प्रसङ्गः कुतः आगतः? आमामाम्, मतुब् विषये एका कारिका प्रसिद्धा अस्ति, भूमनिन्दास्तुति। अत्र पश्यतु, दर्शयामि, तदर्थं सूत्रं द्रष्टव्यं। तदस्यास्त्यस्मिन् इति मतुब् अत्र काशिकायां पश्यतु। अत्र अत्र भूमनिन्दा प्रशंसासु नित्ययोगे तिशायने संसर्गेऽस्ति विवक्षायां भवन्ति मतुवादयः। भाष्यस्य कारिका अस्ति। एतेषु अर्थेषु एते मतुप् इत्यादयः प्रत्ययाः भवन्ति। प्रसिद्धार्थः तु स एव, कः? तदस्यास्त्यस्मिन् इति मतुप्। सम्यक्। परन्तु तत्र प्रशंसा इत्यपि अर्थः अस्ति, अतः तत्र प्रशस्ताः केशाः इति अर्थः उक्तः प्रशंसार्थे। स्पष्टं महोदय? स्पष्टं महोदय। अग्रे दाम उदरे यस्य, अत्र उत्तरखण्डे सप्तमी विद्यते, क्वचित् पूर्वखण्डे वर्तते। यथा कण्ठे कालः, अत्र कोऽपि नियमः अस्ति? अस्ति। तत्र यद्यपि बहुव्रीहिविषये साम उत्सर्गः कः अस्ति? उत्सर्गनियमः नाम सामान्यनियमः। व्याकरणे उत्सर्गापवादव्यवस्था श्रुता स्यात् खलु भवति। उत्सर्गः कः अस्ति? उत्सर्गः अस्ति यत् अनेकं प्रथमान्तम् अन्यपदार्थे समस्यते, सः बहुव्रीहिः भवति। यथा प्राप्तम् उदकं यं ग्रामं सः प्राप्तोदकः ग्रामः, तत्र प्राप्तम् उदकं प्रथमान्तम् अस्ति।
पीतमम्बरं यस्य सः पीताम्बरः, पीतमम्बरं प्रथमान्तम् अस्ति। परन्तु क्वचित् व्यधिकरणबहुव्रीहिः अपि भवति। एषः यः बहुव्रीहिः उक्तः सः अस्ति समानाधिकरणः बहुव्रीहिः, जहां पर समस्यमान पदों में एक ही विभक्ति प्रथमा विभक्ति ही होती है वह समानाधिकरण विभक्ति कहलाता है। जहां पर उल्टा हो जाए या गड़बड़ हो जाए, गड़बड़ मतलब कि एक पद तो हो गया प्रथमांत और दूसरा हो गया सप्तम्यंत, या दोनों ही पदों की विभक्तियां समान नहीं है, तादृशः बहुव्रीहिः व्यधिकरणो बहुव्रीहिः इत्युच्यते। तर्हि अत्र व्यधिकरणबहुव्रीहिः अस्ति। कुत्र? दाम उदरे यस्य सः दामोदरः इति। तत्रापि नियमः अस्ति वस्तुतः। बहुव्रीहौ नाम उत्सर्गः तु उक्तः, तस्य अपवादः कः? अपवादः एषः एव, कः? कि भैया व्यधिकरण बहुव्रीहि भी होता है, परंतु तत्र विनिगमकं किं, प्रमाणं किं? प्रमाणमस्ति सप्तमी विशेषणे बहुव्रीहौ, यह सूत्र। इस सूत्र में कहा है कि बहुव्रीहि में सप्तम्यंत पद जो है और जो विशेषण पद है उसका पूर्व निपात होगा। तो ठीक है, यद्यपि सप्तम्यंत पद के साथ बहुव्रीहि समास नहीं कहा सूत्रकार ने, पुनरपि सप्तम्यंत पद का पूर्व निपात कह रहे हैं सूत्रकार। किस सूत्र से? सप्तमी विशेषण है बहुव्रीहौ। तो सूत्रकार का सप्तम्यंत पद का पूर्व निपात कहना ही इस बात का ज्ञापन करता है कि बहुव्रीहि व्यधिकरण भी होता है, इसलिए कंठे कालः यस्य सः कंठे कालः एवं खलु। तर्हि अत्र जिज्ञासा अग्रिमा भवति, भोः सप्तमी विशेषणे बहुव्रीहौ इत्यनेन सूत्रेण सप्तम्यन्तस्य पदस्य पूर्वनिपातः उच्यते। तर्हि तु कंठे कालः इत्यादयः प्रयोगाः तु युज्यन्ते। यत्र सप्तम्यन्तं समस्तपदेषु परतः श्रूयते तत्र का गतिः? यथा दाम उदरे यस्य इति चेत् तत्र वार्तिकमस्ति। गड्वादिभ्यः परा सप्तमी वाच्या, वही मिलेगा ये वार्तिक। कहाँ? सप्तमी विशेषण बहुव्रीहौ इत्यत्र प्रायः, अथवा सिद्धांत कौमुदी में बहुव्रीहि के अंत में देख लीजिएगा, वहां मिलेगा। गड्वादि गण में पड़े हुए जो शब्द हैं उनमें सप्तम्यंत परे होगा, पूर्व नहीं होगा। अतः तत्र गड्वादिगणः च आकृतिगणः, तत्र दामोदरादयः शब्दाः अपि अन्तर्भावयितुं शक्यन्ते। अतः सप्तम्यन्तस्य पूर्वनिपातः न परनिपातः एव बहुव्रीहौ भवति इति वक्तव्यम्। अतः एते शब्दाः अपि सिद्ध्यन्ति। यत्र सप्तम्यन्तं पूर्वं श्रूयते तत्र तु सप्तमी विशेषणे बहुव्रीहौ अस्ति एव, यत्र सप्तम्यन्तं परपदरूपेण श्रूयते तत्रापि वार्तिकादिविधानानि सन्ति एव। स्पष्टम्? अस्तु महोदय, सामान्यतः महोदय यथा पीतम् अम्बरं यस्य सः, अत्र कथं निर्णय कर्तव्यं महोदय? पूर्वनिपात किम्? हाँ, उक्तं खलु, पी- सप्तमी विशेषणे बहुव्रीहौ। सप्तम्यंत का तो अभी उदाहरण कहा है, परंतु विशेषण जो होगा बहुव्रीहि में वो पहले लगेगा। पीतम अंबरम यस्य सः इति विग्रहे विशेषण पदम किम अस्ति? पीतम्। बस अस्तु महोदय, बात खत्म। धन्यवादः महोदय। वैकुंठ इत्यस्य पदस्य केचन अंशान् पुनः वदतु। के अंशाः अत्र ज्ञातुम् इष्यन्ते? विगता कुण्ठा यस्य सः विकुण्ठः। महोदय, विगता कुण्ठा इत्युक्ते, विगता इत्युक्ते महोदय नाश न महोदय? हाँ, समाप्त हो गया, समाप्ता यस्य कुण्ठा। कुण्ठा यस्य समाप्ता। तो महोदय अनेन विकुण्ठम् इति पदं प्राप्तं। हाँ, विकुण्ठम् इति जातम्। पदं प्राप्तं विकुण्ठम् तत् इति किं अर्थ। तत् किं तत् किं तद् हाँ, तद् ज्ञानम् अथवा स्थानम्, अर्थद्वयं कथितं तत्र कोशे यद् भवता चित्रं प्रेषितं खलु। आम् आम् महोदय, आम् महोदय, तर्हि ज्ञानमपि च स्थानं। हा, तर्हि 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 मतु तादृशं विकुण्ठम् अस्य अस्ति इति विकुण्ठः। अस्तु महोदय, एकं तु सम्यक् अवगतं महोदय। सोरि, विकुण्ठः न, वैकुण्ठः। तस्मिन् ज्योत्सनादित्वात् अण् प्रत्ययः। अण् प्रत्ययं कृत्वा वैकुण्ठ इति सिद्ध्यति हा, महोदय। हा, वैकुण्ठ इत्युक्ते ज्ञानमपि, वैकुण्ठ इत्युक्ते स्थानमपि। स्थानमपि, हा। स्थानम् इत्युक्ते महोदय महोदय कथं संगतिः अस्ति महोदय? विगता कुण्ठा, कुण्ठा अतएव विगता इत्युक्ते कश्चन ज्ञानं। कश्चन हा, ज्ञानं। हाँ, कश्चन स्थानविशेषे विशेषः अस्ति, तस्मिन् अर्थे, तस्मिन् स्थानविशेषार्थे एषः शब्दः रूढः, तावदेव।
तत्र वहां पर यथावत हम वी और कुंठा का अर्थ लेंगे ही ऐसा आवश्यक नहीं है। रूढशब्देषु तथा भवति व्युत्पत्तिः व्याकरणदृष्ट्या व्युत्पत्तिः दर्शयितुं शक्यते, परंतु यथावत वो व्युत्पत्ति के शब्द उस संज्ञा में अनवर्थ रूप से बैठे ऐसा आवश्यक नहीं है, तथापि भवति। अस्तु अस्तु महोदय, अत्र वैकुण्ठ इति यदि स्थानम् इति निर्दिश्यते तत्र महोदय योगरूढ इति मन्यते। हाँ, वस्तुतः विकुण्ठ शब्दस्य साक्षात् स्थानम् इति अर्थम् उक्तवान् अस्ति खलु। हाँ, यदि वक्तुं शक्यते यद्, परन्तु तदर्थम् अहं बहु प्रामाण्येन वक्तुं न शक्नुवन् अस्मि। तदर्थम् एकवारं पुराणं पठनीयम्। यदि योग रूढ़ का अर्थ वहां पर ले रहे हैं तो ऐसा स्थान विशेष जिसकी कुंठा चली गई हो, क्या यह संभव है? यदि संभव है तो योग रूढ़ता आ जाएगी और योग रूढ़ परतया से अर्थं स्वीकुर्मः, परन्तु तदर्थं पुराणं द्रष्टव्यं भवेत्। मम तावदध्ययनं नास्ति पुराणे महोदय। अस्तु महोदय, तत्र अग्रिमं पङ्क्ति अपि एका अस्ति न महोदय, आश्रयत्वेन, तस्य को अर्थः महोदय? कुत्र कुत्र अस्ति आश्रयत्वं? महोदय अंकितं भवान् प्रेषितवान् तत्र वा? आमां महोदय। कुत्र अस्ति? यत्र भवता अंडरलाइन कृतं तत्र, हाँ हाँ अस्तु एकक्षणं। हाँ, विकुण्ठं ज्ञानं स्थानं वा अस्ति स्वरूपत्वेन आश्रयत्वेन वा यस्य। अच्छा अच्छा, ठीक है। मतलब वो ज्ञान ही जिसका रूप है, हाँ? मतलब वो ज्ञान ही विकुण्ठं ज्ञानम, विकुण्ठं ज्ञानम यस्य अस्ति इत्यर्थ है अण, परंतु किस रूप में वो उसका ज्ञान है? स्वरूप में, मतलब उसका स्वरूप, अपना रूप ही वो ज्ञान रूपी है। अथवा दूसरा क्या कहा? आश्रयत्वेन, मतलब कि ज्ञान ही जिसका आश्रय है, तादृशं वैकुंठम इति अभिप्रायः। अवगतं वा? अवगतं महोदय। महोदय एकः अन्यः अस्ति महोदय, अस्मिन्नेव अनुच्छेदे विकुण्ठानां जीवानाम् अयं नियन्ता ज्ञानदा वा, अस्य पङ्क्तेः को अर्थः महोदय? कुत्र कुत्र अस्ति? उपरि वा अधः वा? हाँ, अधः विगता कुंठा कुत्र? अधः वा? विकुण्ठानां जीवानाम् अयं नियन्ता ज्ञानदा वा। जो आपने पहला अंडरलाइन किया है उससे ऊपर है या नीचे? नीचे है हाँ, अच्छा महोदय। अच्छा, ठीक है, आगतवान् यद्वा इत्यतः वदतु। हाँ, आगे। विकुण्ठानां जीवानां, विकुण्ठ शब्दः जीवार्थे प्रयुक्तः अस्ति अत्र। यतः जीव भी तो ऐसे होते हैं ना जिनकी कुंठा विगत हो जाती है, नाश हो जाती है। और कुंठा यदि उत्पन्न हुई है तो उसका नाश तो जरूर होता है। आजीवन भी अस्तु। कुंठा यदि रही तो भी मरणोपरांत तो कुंठा होगी ही होगी ना। तर्हि विकुंठाः के? विकुंठाः जीवाः। विकुंठानाम अर्थात, और इज इक्वल टू, विकुंठानाम इज इक्वल टू जीवानाम अयम एषः नियन्तः अथवा ज्ञानदः अस्ति, सः वैकुण्ठः अस्ति। तर्हि तत्र विकुण्ठः शब्दात् तस्येदम् इत्यनेन अण भविष्यति, अथवा शेष इत्यनेन अण भविष्यति, तस्येदम् इत्यर्थे। अतः वैकुण्ठः इति रूपमपि सिद्धं भवति। एवमपि व्युत्पत्तिप्रकारः तत्र दर्शितः। अस्तु महोदय। महोदय इत्युक्ते जीवानाम् अयं नियन्तां करोति अथवा ज्ञानं ददाति। हाँ, नाम तेषां एवम्? नियन्त्रकः अथवा तेभ्यः ज्ञानस्य दाता। अस्तु महोदय, अस्तु महोदय, अवगतं महोदय। अस्तु अस्तु महोदय। अस्तु महोदय, सम्यक् उत्तमाः प्रश्नाः भवन्ति भवतः। भवान् पुनरपि, महोदय हाँ जी, अद्यतन कक्षा अपि प्रश्नद्वयमस्ति महोदय। हाँ महोदय वद, एकं तु प्रथममेव महोदय, हाँ दैत्य अरि महोदय, तत्र अग्रे पुंसि सामान्य देव च गरुडध्वजे इति व्याख्याने लिखितं महोदय। हाँ, दैत्यारिः पुंसि हाँ, सामान्य। अस्य को अर्थः महोदय? हाँ हाँ, देखो भैया, सामान्य देव वा सामान्य गरुडध्वज। देव के अर्थ में और गरुड़ के ध्वज के अर्थ में दैत्यारी शब्द पुल्लिंग में होता है, परंतु एषा अस्तु पंक्तिः कुत्रते इति तु द्रष्टव्यम्। अस्तु कदाचित् महोदय। अस्य एकः अन्यः व्याख्या। प्रश्नः, हाँ वदतु। एकः अन्यः प्रश्नः अस्ति महोदय। विद् इति धातुपाठे आम् पंचसु स्थलेषु आम् लभते महोदय। आम्। तत्र प्रत्येकस्य गणस्य
अनेकार्थत्वात् इति सिद्धान्त अस्ति महोदय प्रत्येकस्य धातु कृते। प्रत्येकं धातोः अपि अनेकार्थत्वं भवति इति सिद्धान्तः अस्ति महोदय। अस्तु महोदय। परन्तु अत्र यद्यपि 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 पंचसु गणेषु वर्तते, तत्र महोदय केवल तिङन्त लाभार्थकः एव गृहीतुं सिद्ध्यर्थं शक्यते। पंचसु गणे। हाँ जी, अस्तु वदतु। आम्। हाँ महोदय यदा अत्र अर्थ अस्ति प्राप्ति, विद् लभे हाँ, लाभः लाभः तदादिगणस्य अर्थात् प्राप्ति प्राप्तिः। लाभः। तो हम्म। इत्युक्ते महोदय वेदस्य प्राप्ति इति को अर्थः? सः तु वेदस्य रचयिता एव न महोदय, विष्णुः। हाँ, तथा वेदकृत् वेदविद् इति महोदय यदा गीतायाम् उच्यते। अत्र समन्वयनं कथं भवितुं, कुत्र गतः गोविन्दजी? प्राप्ति इत्युक्ते महोदय प्राप्नोति न महोदय। लाभः अर्थात् प्राप्तिः, विद्युल्लाभे। प्राप्तिः। हाँ, तत्र एकम् उक्तवान् खलु सः, पश्यतु कुत्र अस्ति, पङ्क्तिं दर्शयतु मां पुण्डरीकं दैत्यारी गोविन्दः। कहाँ गया दैत्यानां परिः? हाँ, तथा तथा अत्र पश्य, तथा अत्र सः किमपि उक्तवान् आसीत्, पश्यतु किम्। हम्म, मत्स्यादिरूपेण वेदाहरणाद्वा, कोई मत्स्यावतार हुआ था, उसमें वेद का आहरण भी इसने किया था, इसलिए ये गोविंद है। अब ये पौराणिक प्रसंग जानना पड़ेगा, कः अयं प्रसंगः इति द्रष्टव्यम्। अतः तस्मिन् सः वेदानां प्राप्तिं कृतवान् मत्स्यावतारे। तत् आदि शब्दः अस्ति, तर्हि केवल मत्स्य ही नहीं था, और अवतारों में भी जो है उसने वेद की प्राप्ति की है, तेषाम् उद्धरणात् वा अथवा किमपि वा। एवं खलु। इदानीं पश्यन्तु, पौराणिकप्रसङ्गानुसारं सङ्गतिः शक्यते, बहुविधरीत्या शक्यते, परन्तु पौराणिककथा तत्र सम्यक् ज्ञातव्या। इदानीं यथा उपरि कृतं खलु, वराहरूपेण उद्धरणात्, मतलब कि गौः नाम धेनु, गौः नाम पृथ्वी, पृथ्वी की जो प्राप्ति की जिसने, वो कौन है? गोविंदः। तरी पृथ्वी की प्राप्ति कैसे भैया? विष्णु तो सर्वव्यापक है, वो कैसे पृथ्वी की प्राप्ति कर लेगा? तादृश एव प्रश्नः अत्रापि अस्ति खलु। यथा भवता उक्तं यत् सः तु वेदस्य रचयिता, वेद की प्राप्ति का क्या अर्थ बनता है वहां पर इति चेत, पुराण प्रसंग में जब पृथ्वी लगी डूबने, या मतलब कि जल निमग्न हो गई, तो उसने पृथ्वी की प्राप्ति अपनी सीमों पर की, और फिर जो है उसको पानी से बाहर लाया। एतादृश एव प्रसंगः कश्चन अत्र वेदविषये अपि स्यात्, तदर्थं पुराणप्रसङ्गः ज्ञातव्यः महोदय, इत्येव वदामि सद्यः तु। अस्तु महोदय, एवं चिन्तनीयम्। हा, हा। अस्तु महोदय, धन्यवादः महोदय। अस्तु अस्तु। मत्स्यावतारं धृत्वा वेदान् रक्षा करोति। हा, अतएव स्यात्, अतएव स्यात् महोदय, अतएव स्यात्। उत्तमं। महोदय दैत्यारी हा, अपि च पूर्वं वयं पठितवन्तः नवमे श्लोके हम्म। दानवारयः। दानवारयः, दानवानाम् अरिः। हा, तत्र देवानां तद् नाम अस्ति, एवम् अत्र विष्णोः नाम अस्ति दैत्यारी, आम्, आम्। अतः एव तत्र उक्तमस्ति इति भासते। तत्र तत्र इदानीं दर्शितवान् खलु, आमाम् देवानाम् अपि। आमाम्। हरि ओम् महोदय। आम्। न भवत्या का विवक्षा इति पुनः वदति वा? पूर्वम् इदानीमेव दैत्यारी इत्यस्य व्याख्या यदा व्याख्यानं यदा भवान् दर्शितवान् स्क्रीन् उपरि, तत्र देवानाम् अपि नाम भवति इति किञ्चित् लिखितमासीत् तत्र। दैत्यारिः पुंसि अत्र वा? दैत्यानाम् अरिः, दैत्यारी पुंसि सामान्यदेवे च सामान्यदेवे च। आमां, तदेव तत्र सामान्यदेवानामपि दैत्यारी इति इति नाम नाम भवति। भवति, सत्यं भवितुमर्हति। प्रसङ्गानुरोधेन तत्र अस्माभिः निश्चयः करणीयः, अत्र विष्णोः अर्थः स्वीकरणीयः वा सामान्यदेवार्थः स्वीकरणीयः? तदेव। सम्यक् सम्यक्। हा, अन्यत् किमपि मान्यः? तर्हि वयं
अग्रिमे पाठे अद्य तु एकोनविंशः श्लोकः पठितः। अग्रिमपाठे 20 श्लोकमपि द्रक्ष्यामः उपेन्द्र इत्यतः आरभ्य। तर्हि यदि प्रश्नः नास्ति वयं मङ्गलाचरणं कुर्मः अधुना। अस्तु मान्य। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च। तर्हि एवञ्च प्रथमकाण्डस्य स्वर्गवर्गस्य एषः कथितः 18 पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमविषयमादाय उपस्थितः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।